श्रीमन्नारायणीयं यनवयवदशकं स्यमन्तकोपाख्यानमु सत्राजितस्त्वमथ लुब्धवदर्कलब्धं दिव्यं स्यमन्तकमणिं भवन्न याचीहि तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वैरतां चलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गभुविवहन्प्रापमृगयाम् अहाने सं सिंहो मणिमहसि मां सभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसुः सत्राजिद्गिरिमनुजवनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिगुहाम् भवन्तमवितर्कयन् अतिवयः स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैहरोद्धुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं जय मुष्टिभिः चिरं तव समर्चनं व्यधितभक्तचूडामणिः बुद्ध्वा तेन दत्ताम् नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन् सपदि च सत्राजिते मणिं प्रादाः तदनुसखलु व्रीडा लोलो विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्तेवादान्मणिं गहनाशयः व्रीडाकुलां रमयति त्वयि सत्यभा कौन्तेयदाह कथयाथ कुरून् प्रयाति ही गान्धिनेयकृतवर्मगिरा निपात्या सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरूनुपगतामवलोक्यकां तां हत्वा दृतं शतधनुं समहर्षयस्ताम् रत्नेशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षत धार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोजहिंसाम् अक्रूरतो मणिमनाहृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति भक्तस्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव का पतमतिः जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तम् आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे వినిధాయ తుష్యన్ పవనీశ పాయా శ్యమంతకొపాఖ్యానము అను ఎనభి ఒకటవ దశకం సమాప్తం నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవిందారాయణ నారాయణ గోవింద लक्ष्मी नारायण नारायण गोविन्द